तस्मिन् मघोनः त्रिदशान् विहाय सहस्रमक्ष्णाम् युगपत्पपात प्रयोजनापेक्षितया प्रभूणाम् प्रायश्चलम् गौरवमाश्रितेषु। तस्मिन्निति मघोनः इन्द्रस्य अक्षिणाम् सहस्रम् त्रिरावृत्ता 10 परिमाणम् एषामिति 13 देवान् संख्यया व्यया आसन्नादूरादिकसंख्याः संख्येये इति बहुव्रीहिः। बहुव्रीहौ संख्येये इति डच् प्रत्ययः। उक्तार्थत्वात् शुचः निवृत्तिः। विहाय त्यक्त्वा तस्मिन् कामे युगपत् पपात। सहस्रेण अक्षिभिः अद्राक्षीत् इत्यादरातिशयोक्तिः। ननु सुचिरपरिचितानेक सुरपरित्यागेन भगवतः महेन्द्रस्य कथम् अकाण्डे तस्मिन् एकस्मिन् पक्षपात इत्याशङ्क्य अर्थान्तरम् न्यस्यति। प्रायः भूम्ना प्रभूणाम् आश्रितेषु सेवकेषु विषये गौरवम् आदरः प्रयोजनापेक्षितया कार्यार्थित्वेन हेतुना चलम् चञ्चलम्। फलतन्त्राः प्रभवः न तु गुणतन्त्राः इति भावः। स वासवेनासनसन्निकृष्टम् इतो निषीदेति विसृष्टभूमिः भर्तुः प्रसादम् प्रतिनन्द्य मूर्ध्ना वक्तुम् मिथः प्राक्रमतैव मेनम्। स इति सः कामः वासवेन इन्द्रेण आसनस्य सिंहासनस्य सन्निकृष्टम् सन्निहितम् आसनसन्निकृष्टम् यथा तथा। शेषषष्ठ्या अयम् समासः। कृद्योगलक्षणया तु न लोकाव्ययनिष्ठा खलर्थतॄणाम् इति षष्ठीनिर्देशात्। इतो निषीद इह उपविशेति विसृष्टभूमिः दत्तावकाशः सन् भर्तुः स्वामिनः प्रसादम् अनुग्रहम् मूर्ध्ना प्रतिनन्द्य सम्भाव्य मिथः रहसि मिथोऽन्योन्यम् रहस्यपि इत्यमरः। एनम् इन्द्रम् एवम् वक्ष्यमाणप्रकारेण वक्तुम् प्राक्रमत उपक्रान्तवान्। प्रोपाभ्याम् समर्थाभ्याम् इत्यात्मनेपदम्। आज्ञापय ज्ञातविशेषपुंसाम् लोकेषु यत्ते करणीयमस्ति अनुग्रहम् संस्मरणप्रवृत्तम् इच्छामि संवर्धितमाज्ञया ते। आज्ञापयेति हे पुंसाम् ज्ञातविशेष ज्ञातसार ज्ञातपुंविशेषेत्यर्थः। सापेक्षत्वेऽपि गमकत्वात् समासः। आज्ञापय तदिति शेषः। उत्तरवाक्ये यच्छब्दप्रयोगान्न पूर्ववाक्ये तच्छब्दप्रयोगनिर्बन्धः। किम् तदित्याह लोकेषु ते तव यत्करणीयम् कर्तव्यम् अस्ति संस्मरणेन प्रवृत्तम् उत्पन्नम् ते तव अनुग्रहम् प्रसादम् आज्ञया नियोगेन संवर्धितम् वृद्धिम् गमितम् इच्छामि। संस्मरणकृतम् अनुग्रहम् केनचिन्नियोगेन वर्धय। क्वचित् कर्मणि नियुङ्क्ष्वेत्यर्थः। अन्यथा मे नास्ति परितोषः इति भावः। तुमुन्नन्तपाठे निजर्थे यत्नः कार्यः न च मे किञ्चिदसाध्यमस्तीत्याह। केनाभ्यसूया पदकाङ्क्षिणा ते नितान्तदीर्घैर्जनिता तपोभिः
यावद्भवत्या हितसायकस्य मत्कार्मुकस्यास्य निदेशवर्ती। केनेति पदकाङ्क्षिणा स्वाराज्यकामेन केन पुंसा नितान्तदीर्घैः अतिप्रभूतैः तपोभिः ते तव अभ्यसूया ईर्ष्या जनिता तं ब्रूहीति शेषः। किमर्थम्? यावत् यतः सः भवद्वैर्याहितसायकस्य संहितबाणस्य अस्य मत्कार्मुकस्य निदेशे वर्तत इति निदेशवर्ति आज्ञावशः भवति। अविलम्बेनैव भविष्यतीत्यर्थः। वर्तमानसामीप्ये वर्तमानवद्वा इति लट्। असम्मतः कस्तव मुक्तिमार्गम् पुनर्भवक्लेशभयात् प्रपन्नः बद्धश्चिरम् तिष्ठतु सुन्दरीणाम् आरेचितभ्रूचतुरैः कटाक्षैः। असम्मत इति तव असम्मतः कः पुनर्भवः पुनरुत्पत्तिः संसार इति यावत् तत्र ये क्लेशाः जन्मजरामरणादयः तेभ्यः भयात् मुक्तिमार्गम् प्रपन्नः तं वद। यतः सोऽपि आरेचिताभिः एकैकशः विवर्तिताभिः भ्रूभिः चतुरैः सुन्दरीणाम् कटाक्षैः बद्धः चिरम् तिष्ठतु। आरेचितलक्षणम् तु स्याद्भ्रुवोर्ललिताक्षेपात् एकस्या एव रेचितम् तयोर्मूलसमुक्षेपम् कौटिल्याद्भ्रुकुटिम् विदुः इति। अध्यापितस्योशनसापि नीतिम् प्रयुक्तरागप्रणिधिर्द्विषस्ते कस्यार्थधर्मौ वद पीडयामि सिन्धोस्तटावोघ इव प्रवृद्धः। अध्यापितस्येति उशनसा शुक्रेण नीतिम् नीतिशास्त्रम् अध्यापितस्यापि अपिशब्दात् शुक्रशिष्याणाम् अप्रधृष्यत्वम् गम्यते। मतिबुद्धि इत्यादिना द्विकर्मकात् इङ् धातोः ण्यन्तात् प्रधाने कर्मणि क्तः अप्रधाने दुहादीनाम् ण्यन्ते कर्तुश्च कर्मणः इति वचनात्। ते द्विषः तव शत्रोः कस्य अर्थधर्मौ प्रयुक्तः प्रहितः रागः विषयाभिलाषः एव प्रणिधिः दूतः येन सह अहम् प्रणिधिः प्रार्थनेचरे इति यादवः। प्रवृद्धः ओघः प्रवाहः सिन्धोः नद्याः तटाविव पीडयामि वद। काम् एकपत्नी व्रत दुःखशीलाम् लोलम् मनश्चारुतया प्रविष्टाम् नितम्बिनीम् इच्छसि मुक्तलज्जाम् कण्ठे स्वयं ग्राह निषक्तबाहुम्। कामिति एकः पतिः यस्याः सा एकपत्नी पतिव्रता नित्यम् सपत्न्यादिषु इति ङीप् तस्याः व्रतम् पातिव्रत्यम् तेन दुःखशीलाम् दुःखस्वभावाम् दृढव्रताम् इत्यर्थः। शीलम् स्वभावे सद्वृत्ते इत्यमरः। चारुतया सुन्दरत्वेन हेतुना लोलम् मनः त्वच्चित्तम् प्रविष्टाम् काम् नितम्बिनीम् नारीम् मुक्तलज्जाम् सतीम् कण्ठे स्वयङ्ग्राह निषक्तबाहुम् स्वयं गृह्णातीति स्वयङ्ग्राह। विभाषा ग्रहः इति न प्रत्ययः न च जलचर एव ग्राहः इति नियमः। जलचरे ग्राह एवेति नियमादिति। स्वयं ग्राहा च
सा निषक्तबाहुश्च ताम् तथाभूताम् इच्छसि त्वदर्थे पतिव्रतामपि व्रताद् भ्रंशयिष्यामीत्यर्थः। एतच्च इन्द्रस्य पारदारिकत्वात् उक्तम्। तथा च श्रुतिः अहल्यायै जारः इति। त्रिविधा नायिका स्वकीया परकीया साधारणी चेति। तत्र परकीयाम् प्रत्युक्तम्। इतरे प्रति आह। कयासि कामिन् सुरतापराधात् पादानतः कोपनयावधूतः तस्याः करिष्यामि दृढानुतापम् प्रवालशय्या शरणम् शरीरम्। कयेति हे कामिन् कामुक सुरतापराधात् अन्यासङ्गादित्यर्थः। पादानतः प्रणतः सन् कोपनया कोपनशीलया कया स्त्रिया अवधूतः तिरस्कृतः असि। तस्याः शरीरम् दृढानुतापम् गाढपश्चात्तापम् अत एव प्रबालशय्याशरणम् करिष्यामीति। प्रसीद विश्राम्यतु वीरवज्रम् शरैर्मदीयैः कतमः सुरारिः बिभेतु मोघीकृतबाहुवीर्यः स्त्रीभ्योऽपि कोपस्फुरिताधराभ्यः। प्रसीदेति हे वीर प्रसीद प्रसन्नो भव। वज्रम् कुलिशम् विश्राम्यतु उदास्तामित्यर्थः। मदीयैः शरैः मोघीकृतबाहुवीर्यः विफलीकृतभुजशक्तिः कतमः दैत्यदानवादिषु यः कश्चन सुरारिः वा बहूनाम् जातिपरिप्रश्ने डतमच् इति डतमच् प्रत्ययः कोपेन स्फुरिताधराभ्यः स्त्रीभ्यः अपि बिभेतु। किमु वक्तव्यम् पुंभ्य इत्यर्थः। सकृद्भीतः सर्वतो बिभेतीति भावः। भीत्रार्थानाम् भयहेतुः इत्यपादानत्वात् पञ्चमी। तव प्रसादात् कुसुमायुधोऽपि सहायमेकम् मधुमेव लब्ध्वा कुर्याम् हरस्यापि पिनाकपाणेः धैर्यच्युतिम् केममधन्विनोऽन्ये। तवेति किम् बहुना तव प्रसादात् अनुग्रहात् कुसुमायुधोऽपि अतिदुर्बलास्त्रोऽपि अहम् एकम् मधुम् वसन्तमेव सहायम् लब्ध्वा पिनाकः पाणौ यस्य सः पिनाकपाणिः प्रहरणार्थेभ्यः परे निष्ठासप्तम्यौ तस्य हरस्यापि हरः पिनाकी चेति अतिदारुण इति भावः। धैर्यच्युतिम् धैर्यहानिम् कुर्याम् कर्तुम् शक्नुयाम् इत्यर्थः। शकि लिङ् च इति शक्यार्थे लिङ्। अन्ये धन्विनः धनुर्भृतः मम के न केऽपि इत्यर्थः। किम् शब्दः कुत्सायाम्। कुत्सा प्रश्नवितर्केषु क्षेपे किम् शब्द इष्यते इति शाश्वतः। अथोरुदेशाद् अवतार्यपादम् आक्रान्तिसम्भावितपादपीठम् सङ्कल्पितार्थे विवृतात्मशक्तिम् आखण्डलः काममिदम् बभाषे। अथेति अथ स्मरवाक्यश्रवणानन्तरम् आखण्डलः सहस्राक्षः ऊरुदेशात् पादम् आक्रान्त्या आक्रमणेन सम्भावितम् पादपीठम् यस्मिंस्तद्यथा तथा अवतार्य सङ्कल्पितार्थे
हरचित्ताकर्षणरूपे विषये विवृतात्मशक्तिम् कुर्याम् हरस्यापि इत्यादिना प्रकटीकृतस्वसामर्थ्यम् कामम् स्मरन् इदम् वक्ष्यमाणम् बभाषे। सर्वम् सखे त्वय्युपपन्नमेतत् उभे ममास्त्रे कुलिशम् भवांश्च वज्रम् तपो वीर्यमहत्सु कुण्ठम् त्वम् सर्वतोगामि च साधकम् च। सर्वमिति हे सखे, सखे इति सम्बोधनम् गौरवार्थम्। सर्वमेतत् त्वयि उपपन्नम् सिद्धम्। मम कुलिशम् वज्रम् भवांश्च उभे अस्त्रे। तत्र वज्रम् तपोवीर्येण तपोबलेन महत्सु प्रबलेषु कुण्ठम् प्रतिबद्धप्रसरम्। त्वम् अस्त्रम् सर्वतोगामि च साधकम् च तापसेष्वपि अकुण्ठमित्यर्थः। अवैमिते सारम् अतः खलु त्वाम् कार्ये गुरुणि आत्मसमम् नियोक्ष्ये व्यादिश्यते भूधरताम् अवेक्ष्य कृष्णेन देहोद्वहनाय शेषः। अवैमीति हे सखे, ते सारम् बलम् अवैमि वेद्मि। अतः खलु अत एव आत्मसमम् मत्तुल्यम् त्वाम् गुरुणि महति कार्ये तस्मै हिमाद्रेः इति वक्ष्यमाणे नियोक्ष्ये। स्वराद्यन्तोपसर्गादिति वक्तव्यम् इति वार्तिकात् आत्मनेपदनियमः। तथा हि सारपरीक्षापूर्वक एव सर्वत्र नियोग इत्याह। कृष्णेन विष्णुना धरतीति धरः पचाद्यच्। भुवो धरः भूधरः तस्य भावः तत्ताम् भूधरताम् भूधरणशक्तिमित्यर्थः। अवेक्ष्य ज्ञात्वा शेषः सर्पराजः देहोद्वहनाय स्वदेहमुद्वोढुम्। क्रियार्थोपपदस्य इत्यादिना चतुर्थी। व्यादिश्यते नियुज्यते शेषशायीः भगवान्। आशंसता बाणगतिम् वृषाङ्के कार्यम् त्वया नः प्रतिपन्नकल्पम् निबोधयज्ञांशभुजामिदानीम् उच्चैर्द्विषाम् ईप्सितमेतदेव। आशंसतेति वृषाङ्के हरे बाणगतिम् बाणप्रसरम् आशंसता कथयता कुर्याम् हरस्यापि पिनाकपाणेः इत्यादिनेति शेषः। त्वया नः अस्माकम् कार्यम् प्रतिपन्नकल्पम् अङ्गीकृतप्रायम् ईषदसमाप्तौ इत्यादिना कल्पप्रत्ययः। कथमेतत् अत आह। इदानीम् उच्चैः उन्नताः द्विषः येषाम् तेषाम् उच्चैर्द्विषाम् यज्ञांशभुजाम् देवानाम् एतेन द्विषल्लुप्तयज्ञभागत्वम् सूच्यते। ईप्सितम् आप्तुम् इष्टम् एतदेव हरेः बाणप्रयोगरूपमेव निबोध। हरायत्तम् बुध्यस्वेत्यर्थः। बुधबोधने इति धातोः लोट्। अत्र आशंसता प्रार्थयमानेन इति नाथव्याख्यानम् अनाथव्याख्यानम्। आङ्पूर्वयोः शास्तिसंसत्योः इच्छार्थत्वे आत्मनेपदनियमात् याचनार्थत्वस्य अप्रामाणिकत्वात्। कुर्याम् हरस्यापि इत्यत्र अनयोः अभावात् अयोगाच्चेति। किम् तत्कार्यम् कथम् वा तस्य हरायत्तत्वम् कुतो वा मदपेक्षा इत्यत्र आह।
अमीहि वीर्यप्रभवम् भवस्य जयाय सेनान्यमुशन्ति देवाः स च त्वदेकेषु निपातसाध्यः ब्रह्माङ्गभूः ब्रह्मणि योजितात्मा। अमी इति हि यस्मात् अमी देवाः जयाय शत्रुजयार्थम् भवस्य हरस्य वीर्यप्रभवम् तेजःसम्भूतम् सेनान्यम् सेनापतिम् उशन्ति कामयन्ते। वचकान्तौ इति धातोर्लट् ब्रह्मणाम् सद्योजातादिमन्त्राणाम् अङ्गानाम् हृदयादिमन्त्राणाम् भूः स्थानम् ब्रह्माङ्गभूः कृतमन्त्रन्यास इत्यर्थः। ब्रह्मणि निजतत्वे वेदस्तत्त्वम् तपो ब्रह्म ब्रह्मा इत्युभयत्रापि अमरः योजितात्मा नियमितचित्तः मन्त्रन्यासपूर्वकम् ब्रह्म ध्यायन्नित्यर्थः। स भवश्च त्वदेकेशोः तव एकबाणस्य निपातेन साध्यः अनन्यसाध्यः अयमस्मिन्नवसर इति भावः। तस्मै हिमाद्रेः प्रयताम् तनूजाम् यतात्मने रोचयितुम् यतस्व योषित्सु तद्वीर्यनिषेकभूमिः सैव क्षमेत्यात्मभुवोपदिष्टम्। तस्मा इति यतात्मने नियतचित्ताय तस्मै भवाय रुच्यर्थानाम् प्रीयमाणः इति सम्प्रदानत्वात् चतुर्थी। प्रयताम् हिमाद्रेः तनूजाम् पार्वतीम् रोचयितुम् यतस्व भवितव्यम् चात्र पार्वत्यैवेत्याह। योषित्सु स्त्रीषु मध्ये यतश्च निर्धारणम् इति सप्तमी। क्षमा शक्ता तस्य हरस्य वीर्यम् रेतः तस्य निषेकः शरणम् तस्य भूमिः क्षेत्रम् सा पार्वत्येवेति आत्मभुवा ब्रह्मणा उपदिष्टम्। उभे एव क्षमे वोढुम् इत्यादिना उक्तमित्यर्थः। सापि इदानीम् सन्निकृष्टैव तस्येति आह। गुरोर्नियोगाच्च नगेन्द्रकन्या स्थाणुम् तपस्यन्तमधित्यकायाम् अन्वास्त इत्यप्सरसाम् मुखेभ्यः श्रुतम् मया मत्प्रणिधिः सवर्गः। गुरोरिति नगेन्द्रकन्या पार्वती च गुरोः पितुः नियोगात् शासनात् अधित्यकायाम् हिमाद्रेः ऊर्ध्वभूमौ भूमिरूर्ध्वमदित्यका इत्यमरः। उपाधिभ्याम् त्यकन्नासन्नारूढयोः इति त्यकन्प्रत्ययः। तपस्यन्तम् तपश्चरन्तम् कर्मणो रोमन्थतपोभ्याम् वर्तिचरोः इति क्यङ् प्रत्ययः। ततः शत्रुप्रत्ययः। स्थाणुम् रुद्रम् अन्वास्ते उपास्त इत्यर्थः। इति इदम् मया अप्सरसाम् मुखेभ्यः श्रुतम् न चैतत् ऐतिह्यमात्रमित्याह। स वर्गः सः अप्सरसाम् गणः मत्प्रणिधिः मम गूढचरः प्रणिधिः प्रार्थनेचरे इति यादवः। तद्गच्छ सिद्ध्यै कुरु देवकार्यम् अर्थोऽयमर्थान्तरभाव्य एव अपेक्षते प्रत्ययमुत्तमम् त्वाम् बीजाङ्कुरः प्रागुदयादिवाम्भः। तदिति तत् तस्मात् सिद्ध्यै कार्यसिद्ध्यर्थम् गच्छ देवकार्यम् कुरु। आशिषि लोट् अयमर्थः प्रयोजनम् अर्थान्तरभाव्यः कारणान्तरसाध्यः एव। तच्च
कारणान्तरम् पार्वतीसन्धानमिति भावः। अर्थः प्रकारे विषये वित्तकारणवस्तुषु अभिधेये च शब्दानाम् वृत्तौ चापि प्रयोजने इति विश्वः। तथापि बीजसाध्यः अङ्कुरः बीजाङ्कुरः उदयात् उत्पत्तेः प्रागम्भ इव त्वाम् उत्तमम् प्रत्ययम् चरमम् कारणम् अपेक्षते। प्रत्ययोधीनशपथज्ञानविश्वासहेतुषु इत्यमरः। तस्मात् अस्मिन्नर्थे तव चरमसहकारित्वात् अनन्यसाध्योऽयमर्थः इति भावः। तस्मिन् सुराणाम् विजयाभ्युपाये तवैव नामास्त्रगतिः कृती त्वम् अप्यप्रसिद्धम् यशसे हि पुंसाम् अनन्यसाधारणमेव कर्म। तस्मिन्निति सुराणाम् विजयाभ्युपाये जयस्य उपायभूते तस्मिन् हरे अस्त्रगतिः अस्त्रप्रसरः तवैव नाम नामेति संभावनायाम् अन्येषाम् तु संभावनापि नास्तीति भावः। अतः त्वम् कृती कृतमस्यास्तीति कृती कृतार्थः। तथा हि अप्रसिद्धमपि अनन्यसाधारणमेव कर्म पुंसाम् यशसेहि। इदम् तु प्रसिद्धम् असाधारणम् चेति अतियशस्करमिति भावः। सुराः समभ्यर्थयितार एते कार्यम् त्रयाणामपि विष्टपानाम् चापेन ते कर्म न चातिहिंस्रम् अहो बतासि स्पृहणीय वीर्यः। सुरा इति एते सुराः समभ्यर्थयितारः याचितारः कार्यम् प्रयोजनम् त्रयाणाम् विष्टपानामपि सम्बन्धि सर्वलोकार्थमित्यर्थः। कर्म ते तव चापेन न त्वन्येनेति भावः। अतिहिंस्रम् अतिघातुकम् च न। अहो बत इति सम्बोधने अहो बतानुकम्पायाम् खेदे सम्बोधनेऽपि च इति विश्वः। अथवा अहो आश्चर्ये बतेत्यामन्त्रणे सन्तोषे चेति बतामन्त्रणसन्तोषखेदानुक्रोशविस्मये इति विश्वः। स्पृहणीयवीर्योऽसि आश्चर्यविक्रमोऽसि आश्चर्यम् स्पृहणीयम् च इति नानार्थकोशः। मधुश्च ते मन्मथ साहचर्यात् असावनुक्तोऽपि सहाय एव समीरणो नोदयिता भवेति व्यादिश्यते केन हुताशनस्य। मधुरिति हे मन्मथ असौ मधुश्च वसन्तोऽपि ते साहचर्यात् सहचरत्वादेव अनुक्तोऽपि अप्रेरितोऽपि सहायः सहकार्येव। तथा हि समीरणः वायुः हुताशनस्य अग्नेः नोदयिता प्रेरको भवेति केन व्यादिश्यते। अत्र मधुसमीरणयोः उक्तिमन्तरेण सहायताकरणम् सामान्यधर्मः। स च वाक्यद्वये वस्तुप्रतिवस्तुभावेन पृथङ् निर्दिष्ट इति प्रतिवस्तूपमालङ्कारोऽयम्। तदुक्तम् यत्र सामान्यनिर्देशः पृथग्वाक्यद्वये यदि गम्यौपम्याश्रिता सा स्यात् प्रतिवस्तूपमामता इति। तथेति शेषामिव भर्तुराज्ञाम् आदाय मूर्ध्ना मदनः प्रतस्थे ऐरावतास्फालन कर्कशेन हस्तेन पस्पर्श
तदङ्गमिन्द्रः तथेति तथा अस्त्विति भर्तुः स्वामिनः शेषामिव प्रसाददत्ताम् मालामिव प्रसादान् निज निर्माल्य दाने शेषेति कीर्तिता इति विश्वः माल्याक्षतादिदाने स्त्री शेषा इति वैजयन्तीकेशवौ आज्ञाम् मूर्ध्ना आदाय शिरसा गृहीत्वा मदनः प्रतस्थे समवप्रविभ्यः स्थः इत्यात्मनेपदम् इन्द्रः ऐरावतास्फालनेन प्रोत्साहनार्थेन ताडनेन कर्कशेन परुषेण हस्तेन तदङ्गम् मदनदेहम् पस्पर्श हस्तस्पर्शेन सम्भावयामासेत्यर्थः शेषामिवाज्ञाम् इत्यत्र साधकबाधकप्रमाणाभावात् उपमोत्प्रेक्षयोः सन्देहसङ्कर इति यदि भर्त्रा शेषापि दत्ता तदा ताम् आज्ञामिवेति उपमा अथ न दत्ता तर्हि शेषात्वेन उत्प्रेक्षिता शेषादानम् तु सन्दिग्धमिति स माधवेनाभिमतेन सख्या रत्या च साशङ्कमनुप्रयातः अङ्गव्ययप्रार्थितकार्यसिद्धिः स्थाण्वाश्रमम् हैमवतम् जगाम स इति स मदनः अभिमतेन प्रियेण सख्या सुहृदा माधवेन वसन्तेन रत्या स्वदेव्या च साशङ्कम् सङ्कटम् आपतितमिति सभयम् अनुप्रयातः सन् तथा अङ्गस्य व्ययेनापि प्रार्थिता कार्यसिद्धिः येन सह तथोक्तः शीर्त्वा मृत्वापि सर्वथा देवकार्यम् साधयिष्यामीति कृतनिश्चयः सन्नित्यर्थः हैमवतम् हिमवति भवम् स्थाणोः रुद्रस्य आश्रमम् जगाम तस्मिन् वने संयमिनाम् मुनीनाम् तपः समाधेः प्रतिकूलवर्ती सङ्कल्पयोनेरभिमानभूतम् आत्मानमाधाय मधुर्जजृम्भे तस्मिन्निति तस्मिन् वने स्थाण्वाश्रमे संयमिनाम् समाधिमताम् मुनीनाम् तपसः समाधेः एकाग्रतायाः प्रतिकूलम् वर्तत इति प्रतिकूलवर्ती विरोधी मधुः वसन्तः सङ्कल्पयोनेः मनोभवस्य अभिमानभूतम् गर्वहेतुभूतमित्यर्थः कार्यकारणयोः अभेदोपचारः आत्मानम् निजम् स्वरूपम् आधाय सन्निधाय जजृम्भे प्रादुर्बभूव वसन्तधर्मान् प्रवर्तयामासेत्यर्थः कुबेरगुप्ताम् दिशमुष्णरश्मौ गन्तुम् प्रवृत्ते समयम् विलङ्घ्य दिग्दक्षिणा गन्धवहम् मुखेन व्यलीकनिश्वासमिवोत्ससर्ज कुबेरेति उष्णरश्मौ सूर्ये साहसिके च नायके समयम् दक्षिणायनकालम् सङ्गमकालम् च विलङ्घ्य अकाण्डे व्यतिक्रम्य कुबेरगुप्ताम् धनपतिपालिताम् कुत्सितशरीरेण केनचिद्रक्षिताम् च दिशम् उदीचीम् स्त्रीलिङ्गाक्षिप्ताम् काञ्चिन्नायिकाम् च गन्तुम् चलितुम् सङ्गन्तुम् च प्रवृत्ते सति दक्षिणा दिक् दाक्षिण्यवती नायिका च मुखेन अग्रभागेन वक्त्रेण च वहतीति वहः पचाद्यच् गन्धस्य वहम् गन्धवहम्
अनिलं व्यलीकेन दुःखेन निःश्वासः तं व्यलीकनिःश्वासमिव दुःखे वैलक्ष्ये व्यलीकम् अप्रियाकार्यवस्तुनोः इति वैजयन्ती उत्ससर्ज प्रवर्तयामास स्वभर्तरि समयोल्लङ्घनेन पराङ्गनासङ्गतिम् प्रवृत्ते सति स्त्रियः दाक्षिण्यात् अकिञ्चिद्वदाः दुःखात् निःश्वसन्तीति भावः उत्तरायणे सति मलयानिलाः प्रवृत्ताः इति वाक्यार्थः अत्र उत्प्रेक्षालङ्कारः न च समासोक्तिरेवेयम् उत्प्रेक्षानुप्रविष्टेति शङ्कितव्यम् केवलविशेषणसामर्थ्यादेव अप्रस्तुतप्रतीतौ सा उत्तिष्ठते अत्र तु दक्षिणेति विशेष्यसामर्थ्यादपि नायिका प्रतीयते न च श्लेष एव प्रकृताप्रकृतविषयः उभयश्लेषे श्लिष्टविशेष्यानङ्गीकारात् तस्मात् शब्दशक्तिमूलः अयम् ध्वनिः स च व्यलीकनिःश्वासरूप चेतनधर्मसम्भावनार्थम् दक्षिणस्याः दिशः नायिकया सह अभेदमासादयन् अभेदलक्षणातिशयोक्त्युपजीविनीम् निःश्वासमिवेति वाच्योत्प्रेक्षाम् निर्वहतीति वाच्यसिद्ध्यङ्गभूत इति उत्पश्यामः असूतसद्यः कुसुमान्यशोकः स्कन्धात् प्रभृत्येव सपल्लवानि पादेन नापैक्षत सुन्दरीणाम् सम्पर्कमासिञ्जितनूपुरेण असूतेति अशोकः वृक्षविशेषः सद्यः स्कन्धात् प्रकाण्डात् प्रभृत्येव स्कन्धात् आरभ्येत्यर्थः भाष्यकारवचनात् प्रभृतियोगे पञ्चमीति कैयटः भाष्यम् च मूलात् प्रभृति अग्राद्वृक्षान् तक्ष्णुवन्ति इति कार्तिक्याः प्रभृति आग्रहायणी मासे इत्यादि सपल्लवानि कुसुमानि असूत उभयमपि अजीजनदित्यर्थः आसिञ्जितः नूपुरः यस्य तेन सिञ्जधातोः अकर्मक इत्यादिना कर्तरि तः सुन्दरीणाम् पादेन सम्पर्कम् ताडनम् नापैक्षत सनूपुररवेण स्त्रीचरणेन अभिताडनम् दोहदम् यदशोकस्य ततः पुष्पोद्गमो भवेत् इति तथा हि पादाहतः प्रमदया विकसत्यशोकः शोकम् जहाति बकुलो मुखसीधुसिक्तः आलोकितः कुरबकः कुरुते विकासम् आलोडितस्तिलक उत्कलिको विभाति इति सद्यः प्रवालोद्गमचारुपत्रे नीते समाप्तिम् नवचूतबाणे निवेशयामास मधुर्द्विरेफान् नामाक्षराणीव मनोभवस्य सद्य इति मधुः वसन्त एव इषुकारः प्रवालोद्गमाः पल्लवाङ्कुराः एव चारूणि पत्राणि पक्षाः यस्य तस्मिन् पत्रम् वाहनपक्षयोः इत्यमरः नवम् चूतम् चूतकुसुमम् तदेव बाणः तस्मिन् नवचूतबाणे समाप्तिम् नीते सति सद्यः मनोभवस्य धन्विनः नामाक्षराणीव द्विरेफान् भ्रमरान् निवेशयामास निदधौ अत्र प्रवालपत्र इत्याद्येकदेशविवर्तिरूपकम् मधोः इषुकारत्वरूपम् यन्नामाक्षराणीवेत्युत्प्रेक्षायान्निमित्तम् इत्येकदेशविवर्तिरूपकोत्थापिता इयम् उत्प्रेक्षा वर्णप्रकर्षे सति कर्णिकारम्
दुनोति निर्गन्धतया स्म चेतः प्रायेण सामग्र्यविधौ गुणानाम् पराङ्मुखी विश्वसृजः प्रवृत्तिः। वर्णेति कर्णिकारम् कर्णिकारकुसुमम् अवयवे च प्राण्योषधिवृक्षेभ्यः इत्युत्पन्नस्य तद्धितस्य पुष्पमूलेषु बहुलम् इति लुक्। एवम् अन्यत्रापि द्रष्टव्यम्। वर्णप्रकर्षे वर्णोत्कर्षे सत्यपि निर्गन्धतया हेतुना चेतः दुनोति स्म पर्यतापयत्। लट्स्मे इति भूतार्थे लट् तथा हि प्रायेण विश्वसृजः विधातुः प्रवृत्तिः गुणानाम् सामग्र्यविधौ साकल्यसम्पादनविषये पराङ्मुखी। सर्वत्रापि वस्तुनि किञ्चिद्वैकल्यम् सम्पादयति यथा चन्द्रे कलङ्कः। अतः कर्णिकारेऽपि नैर्गन्ध्यम् युज्यत इति भावः। सामान्येन विशेषसमर्थनरूपः अर्थान्तरन्यासोऽलङ्कारः। बालेन्दुवक्राण्यविकासभावात् बभुः पलाशान्यतिलोहितानि सद्यो वसन्तेन समागतानाम् नखक्षतानीव वनस्थलीनाम्। बालेन्द्विति अविकासभावात् निर्विकासत्वात् मुकुलभावाद्धेतोः बालेन्दुरिव वक्त्राणि अतिलोहितानि अतिरक्तानि पलाशानि किंशुकपुष्पाणि। पलाशे किंशुकः पर्णः इत्यमरः। वसन्तेन पुंसा समागतानाम् सङ्गतानाम् वनस्थलीनाम् स्त्रीणाम् सद्यः सद्यो दत्तानि। पुराणेषु अतिलौहित्याभावादिति भावः। नखक्षतानीव बभुः। अत्र वसन्तस्य वनस्थलीनाम् च विशेषणसाधारण्यात् नायकव्यवहारप्रतीतेः समासोक्तिस्तावदस्ति। नखक्षतानीव इति जातिस्वरूपोत्प्रेक्षा वक्रत्वलौहित्यगुणनिमित्ता जागर्ति। सा च नायकव्यवहाराश्रित समासोक्तिगर्भिण्येव उत्तिष्ठत इत्युभयोः एककालतैव। विशेषणसामर्थ्यात् अप्रस्तुतस्य गम्यत्वे समासोक्तिरिष्यते इति लक्षणम्। लग्नद्विरेफाञ्जनभक्तिचित्रम् मुखे मधुश्रीस्तिलकम् प्रकाश्य रागेण बालारुणकोमलेन च्यूतप्रवालोष्ठमलञ्चकार। लग्नेति मधुश्रीः वसन्तलक्ष्मीः लग्नद्विरेफा एव अञ्जनभक्तयः कज्जलरचनाः ताभिः चित्रम् चित्रवर्णम् तिलकम् पुष्पविशेषमेव तिलकम् विशेषकम्। मुखम् प्रारम्भः तस्मिन्नेव मुखे वक्त्रे प्रकाश्य प्रकटय्य बालारुणकोमलेन बालार्कसुन्दरेण रागेण अरुणिम्ना तेनेव लाक्षारागेण चूतप्रवाल एव ओष्ठः तम् चूतप्रवालोष्ठम् अलञ्चकार प्रसाधयामास। अत्र रूपकालङ्कारः। मृगाः प्रियालद्रुममञ्जरीणाम् रजः कणैर्विघ्नितदृष्टिपाताः मदोद्धताः प्रत्यनिलम् विचेरुः वनस्थलीर्मर्मरपत्रमोक्षाः। मृगा इति प्रियालद्रुमाः राजादनवृक्षाः। राजादनः प्रियालः स्यात् इत्यमरः। तेषाम् मञ्जर्यः तासाम् रजःकणैः विघ्निताः सञ्जातविघ्नाः दृष्टीनाम् पाताः प्रसादाः येषाम् ते तथोक्ताः।
మదోద్ధతాః మృగాః ప్రత్యనిలం అనిలాభిముఖం మర్మరాః మర్మరశబ్దవంతః పత్రమోక్షాః జీర్ణపర్ణపాతాః యాసు తాః వనస్థలీః విచేరుః వనప్రదేశేషు చరంతి స్మ. దేశకాలాధ్వగంతవ్యాః కర్మసంజ్ఞా హ్యకర్మణాం ఇతి చరతేః సకర్మకత్వం. చూతాంకురాస్వాదకషాయకంఠః పుంస్కోకిలో యన్మధురం చుకూజ మనస్వినీ మానవిఘాతదక్షం తదేవ జాతం వచనం స్మరస్య. చూతాంకురేతి చూతాంకురాణాం ఆస్వాదేన కషాయకంఠః రక్తకంఠః. రసభావపథే రక్తే కషాయః ఇతి కేశవః. పుమాన్ కోకిలః పుంస్కోకిలః. పుంగ్రహణం ప్రాగల్భ్యద్యోతనార్థం. మధురం చుకూజేతి యత్తత్ కూజనమేవ మనస్వినీనాం మానవిఘాతే రోషనిరాసే దక్షం స్మరస్య వచనం మానం త్యజతేతి ఆజ్ఞావచనం జాతం. కోకిలకూజిత శ్రవణానంతరం స్మరాజ్ఞప్తా ఇవ మానం జహురిత్యర్థః. హిమవ్యపాయాద్విషదాధరాణాం ఆపాండరీభూతముఖచ్ఛవీనాం స్వేదోద్గమః కిం పురుషాంగనానాం చక్రే పదం పత్రవిశేషకేషు. హిమేతి హిమస్య వ్యపాయాత్ అపగమాత్ విశదాః నీరుజాః అధరాః ఓష్ఠాః యాసాం తాసాం ఆపాండరీభూతముఖచ్ఛవీనాం కుంకుమ పరిహారాదితి భావః. కిం పురుషాంగనానాం పత్రవిశేషకేషు పత్రరచనాసు స్వేదోద్గమః పదం చక్రే. ఘర్మోదయాత్ స్వేదోదయః అభూదిత్యర్థః. విశదాధరత్వం మధూచ్ఛిష్టరాహిత్యాదితి భావః. హేమంతేషు నార్యః బింబోష్ఠేషు మధూచ్ఛిష్టం శీతభయాత్ దదతీతి ప్రసిద్ధం. తపస్వినః స్థాణువనౌకసస్తాం ఆకాలికీం వీక్ష్య మధుప్రవృత్తిం ప్రయత్నసంస్తంభిత విక్రియాణాం కథంచిదీశాః మనసాం బభూవుః. తపస్విన ఇతి స్థాణోః వనం ఓకః ఏషాంతే తపస్వినః తత్రత్యాః మునయః. సమానకాలే ఆద్యంతౌ అస్యాః ఆకాలికీం అకాలభవత్వాత్ ఉత్పత్త్యనంతర వినాశినీం ఇత్యర్థః. ఆకాలికడాద్యంతవచనే ఇతి సమానకాలాత్ ఇకట్ ప్రత్యయః ప్రకృతేః ఆకాల ఆదేశశ్చ నిపాతితః. టిఢ్ఢాణై ఇత్యాదినా ङीप्. కేచిత్ అకాలాత్ దేహాత్ అధ్యాత్మాదిత్వాత్ భవార్థే ఠగిత్యాహుః. తాం ఆకాలికీం మధుప్రవృత్తిం వీక్ష్య ప్రయత్నేన సంస్తంభిత విక్రియాణాం నిరుద్ధ వికారాణాం మనసాం కథంచిత్ ఈశాః నియంతారః బభూవుః. తం దేశమారోపిత పుష్పచాపే రతిద్వితీయే మదనే ప్రపన్నే కాష్ఠాగతస్నేహరసానువిద్ధం ద్వంద్వాని భావం క్రియయా వివవ్రుః. తమితి ఆరోపితం అధిజ్యం కృతం పుష్పచాపం येन తస్మిన్ రతిః ద్వితీయా యస్య తస్మిన్ రతిసహాయే మదనే తం దేశం స్థాణ్వాశ్రమం ప్రపన్నే ప్రాప్తే సతి ద్వంద్వాని స్థావరాణి జంగమాని చ మిథునాని
काष्ठोत्कर्षः काष्ठोत्कर्षे स्थितौ दिशि इत्यमरः ताम् गतः यः स्नेहः इष्टसाधननिबन्धनः प्रेमापरनामा ममताभिमानः प्रेमाना प्रियता हार्दम् प्रेम स्नेहः इत्यमरः त एव रसः तेन अनुविद्धम् सम्पृक्तम् भावम् प्रत्याख्यम् शृङ्गारभावम् क्रियया कार्यभूतया चेष्टया विवव्रुः प्रकटीचक्रुः शृङ्गारचेष्टाः प्रावर्तन्त इत्यर्थः ताश्चेष्टाः आह मधु इत्यादिभिः चतुर्भिः मधुद्विरेफः कुसुमैकपात्रे पपौ प्रियाम् स्वाम् अनुवर्तमानः शृङ्गेण च स्पर्शनिमीलिताक्षीम् मृगीम् अकण्डूयत कृष्णसारः मध्विति द्वौ रेफौ वर्णविशेषौ यस्य सः द्विरेफः भ्रमरः उपचारात् तदर्थोऽपि द्विरेफ उच्यते यथाह कैयटः शब्दधर्मेणाप्यर्थस्य व्यपदेशो दृश्यते यथा भ्रमरशब्दस्य द्विरेफत्वात् द्विरेफो भ्रमरः इति कुसुमम् एव एकम् साधारणम् पात्रम् तस्मिन् मधु मकरन्दम् मधु मध्ये पुष्परसे इति विश्वः स्वाम् प्रियाम् भृङ्गीम् अनुवर्तमानः अनुसरन् पपौ तत्पीतशेषम् पपावित्यर्थः कृष्णश्चासौ सारः शवलश्च कृष्णसारः कृष्णमृगः वर्णो वर्णेन इति समासः स्पर्शेन स्पर्शसुखेन निमीलिताक्षीम् मृगीम् शृङ्गेण अकण्डूयत घर्षितवान् कण्ड्वादिभ्यो यक् इति यक् ततः कर्तरि लङ् ददौ रसात् पङ्कजरेणुगन्धी गजाय गण्डूषजलम् करेणुः अर्धोपभुक्तेन बिसेन जायाम् सम्भावयामास रथाङ्गनाम ददाविति रसात् अतिरागात् करेणुः करिणी करेणुरिभ्याम् स्त्रीनेभे इत्यमरः पङ्काज्जायते इति पङ्कजम् तस्य रेणुः पङ्कजरेणुः तस्य गन्धः अस्य अस्तीति पङ्कजरेणुगन्धि गण्डूषजलम् मुखान्तर्धृतजलम् गजाय ददौ रथाङ्गनामा चक्रवाकः अर्धम् यथा तथा उपभुक्तेन अर्धजग्धेन बिसेन जायाम् सम्भावयामास स्वजग्धशेषम् ददावित्यर्थः गीतान्तरेषु श्रमवारिलेशैः किञ्चित् समुच्छ्वासितपत्रलेखम् पुष्पासवाघूर्णितनेत्रशोभि प्रियामुखम् किम् पुरुषश्चुचुम्ब गीतान्तरेष्विति किम् पुरुषः किन्नरः श्रमवारिलेशैः स्वेदोदबिन्दुभिः किञ्चित् ईषत् समुच्छ्वसिताः विश्लेषिताः पत्रलेखाः यस्य तत् पुष्पाणाम् आसवः मद्यम् पुष्पासवः पुष्पोद्भवमद्यमित्यर्थः वसन्ते मधूकस्य सम्भवात् पुष्पवासितमिति केचित् तेन आघूर्णिताभ्याम् उद्भ्रान्ताभ्याम् नेत्राभ्याम् शोभते इति तथोक्तम् प्रियामुखम् गीतान्तरेषु गीतमध्येषु चुचुम्बे चुचुम्ब पर्याप्तपुष्पस्तबकस्तनाभ्यः स्फुरत्प्रवालोष्ठमनोहराभ्यः लतावधूभ्यः तरवोऽप्यवापुः
विनम्रशाखाभुजबन्धनानि पर्याप्तेति पर्याप्ताः समग्राः पुष्पस्तबकाः एव स्तनाः यासां ताभ्यः स्वाङ्गाच्चोपसर्जनादसंयोगोपथात् इति विकल्पात् न ङीप् स्फुरन्तः प्रवालाः पल्लवाः एव ओष्ठाः तैः मनोहराभ्यः लताः एव वध्वः ताभ्यः सकाशात् तरवः अपि लिङ्गादेव पुंस्त्वं गम्यते विनम्राः शाखाः एव भुजाः तैः बन्धनानि अवापुः ताभिः आलिङ्गिताः इत्यर्थः स्थावराणाम् अपि मदनविकारः अभूत् किमुत अन्येषाम् इति भावः एतच्च तरुलतानामपि चेतनत्वादुक्तम् यथाह मनुः अन्तः संज्ञा भवन्त्येते सुखदुःखसमन्विताः इति अत्र रूपकालङ्कारः श्रुताप्सरो गीतिरपि क्षणेऽस्मिन् हरः प्रसङ्ख्यानपरो बभूव आत्मेश्वराणाम् न हि जातु विघ्नाः समाधिभेदप्रभवो भवन्ति श्रुतेति अस्मिन् क्षणे वसन्ताविर्भावकाले भगवान् हरः श्रुताप्सरोगीतिरपि दिव्याङ्गनागानम् आकर्णयन्नपीत्यर्थः प्रसङ्ख्यानपरः आत्मानुसन्धानपरः बभूव तथा हि आत्मनः चित्तस्य ईश्वराणाम् नियन्तॄणाम् वशिनामित्यर्थः विहन्यन्ते एभिः इति विघ्नाः प्रत्यूहाः घयर्थे कप्रत्ययः जातु कदाचिदपि समाधिभेदे समाधिभञ्जने प्रभवः समर्थाः न भवन्ति लता गृहद्वारगतोऽथ नन्दी वामप्रकोष्ठार्पितहेमवेत्रः मुखार्पितैकाङ्गुलिसंज्ञयैव मा चापलायेति गणान्व्यनैषीत् लतेति अथ लतागृहद्वारम् गतः वामे प्रकोष्ठे अर्पितहेमवेत्रः धारितहेमदण्डः नन्दी नन्दिकेश्वरः नन्दी भृङ्गिरिटस्तुण्डि नन्दिनो नन्दिकेश्वरे इति कोशः मुखे अर्पितायाः सरोषविस्मयस्तिमितावलोकम् निहितायाः एकस्याः अङ्गुलेः तर्जन्याः संज्ञया सूचनया एव संज्ञा स्याच्चेतना नाम हस्ताद्यैश्चार्थसूचना इत्यमरः गणान् प्रमथान् चापलाय चापलम् कर्तुम् मा भवता इति क्रियार्थोपपदस्य इत्यादिना चतुर्थी व्यनैषीत् शिक्षितवान् न केवलम् गणा एव विनीताः किन्तु जरायुजादिचतुर्विधम् प्राणिजातमपि इत्याह निष्कम्पवृक्षम् निभृतद्विरेफम् मूकाण्डजम् शान्तमृगप्रचारम् तच्छासनात् काननमेव सर्वम् चित्रार्पितारम्भमिवावतस्थे निष्कम्पेति निष्कम्पवृक्षम् इदम् उद्भिज्योपलक्षणम् निभृतद्विरेफम् निश्चलभृङ्गम् स्वेदजोपलक्षणमेतत् मूकाण्डजम् निःशब्दपक्षिसरीसृपादिकम् एतेन अण्डजजातिरुक्ता शान्तमृगप्रचारम् जरायुजोपलक्षणमेतत् सर्वमेव काननम् तच्छासनात् नन्दीश्वराज्ञया
చిత్రార్పితారంభం చిత్రలిఖితారంభం ఇవ అవతస్థే నృగవాద్యా జరాయుజాః స్వేదజాః కృమిదంశాద్యాః పక్షిసర్పాదయోండజాః ఉద్భిదస్తరుగుల్మాద్యాః ఇత్యమరః. దృష్టిప్రపాతం పరిహృత్య తస్య కామః పురః శుక్రమివ ప్రయాణే ప్రాంతేషు సంసక్తనమేరుశాఖం ధ్యానాస్పదం భూతపతేర్వివేశ. దృష్టిప్రపాతమితి కామః ప్రయాణే యాత్రాయాం పురోగతః శుక్రః యస్మిన్ దేశే తం పురః శుక్రం దేశమివ ప్రతిశుక్రం ప్రతిబుధం ప్రత్యంగారకమేవ చ అపి శక్రసమో రాజా హతసైన్యో నివర్తతే ఇతి ప్రతిషేధాత్. తస్య దృష్టిప్రపాతం దృగ్విషయం పరిహృత్య ప్రాంతేషు పార్శ్వదేశేషు సంసక్తాః అన్యోన్య సంసృష్టాః నమేరూణాం సురపున్నాగానాం శాఖాః యస్య తత్ తిరోధానయోగ్యం ఇతి భావః. భూతపతేః శివస్య ధ్యానాస్పదం సమాధిస్థానం ఆస్పదం ప్రతిష్ఠాయాం ఇతి నిపాతః. వివేశ స దేవదారుద్రుమవేదికాయాం శార్దూలచర్మవ్యవధానవత్యాం ఆసీనమాసన్న శరీరపాతః త్ర్యంబకం సంయమినం దదర్శ. స ఇతి ఆసన్నశరీరపాతః ఆసన్నమృత్యుః సః కామః శార్దూలచర్మణా వ్యవధానవత్యాం వ్యాఘ్రచర్మాస్తృతాయాం ఇత్యర్థః. మోక్షశ్రీర్వ్యాఘ్రచర్మణి ఇతి ప్రాశస్త్యాదితి భావః. దేవదారుద్రుమవేదికాయాం ఆసీనం ఉపవిష్టం సంయమినం సమాధినిష్టం త్ర్యంబకం త్రినేత్రం దదర్శ. కేచిత్ సాహసికాః త్రిలోచనం ఇతి పేఠుః. త్ర్యంబకమిత్యుక్తే పాదపూరణవ్యత్యాసాత్ త్ర్యంబకమితి పాదపూరణార్థోయమియంగాదేశః ఛాందసః మహాకవిప్రయోగాత్ అభియుక్తైః అంగీకృతః. తమేవ దేవం షడ్భిః శ్లోకైః వర్ణయతి. పర్యంకబంధస్థిరపూర్వకాయం ఋజ్వాయతం సన్నమితోభయాంసం ఉత్తానపాణిద్వయసన్నివేశాత్ ప్రఫుల్లరాజీవమివాంకమధ్యే. పర్యంకేతి పర్యంకబంధేన వీరాసనేన స్థిరపూర్వకాయం నిశ్చలోత్తరార్ధం రుజుః ఆయతశ్చ రుజ్వాయతః తం సన్నమితౌ ఉభౌ అంసౌ యస్య తం తథోక్తం. వృత్తివిషయే ఉపశబ్దస్థానే ఉభయశబ్దప్రయోగ ఇత్యుక్తం కయ్యటేన. ఉత్తానః ఊర్ధ్వతలః యః పాణిద్వయస్య సన్నివేశః సంస్థానం తస్మాత్ అంకమధ్యే ప్రఫుల్లం రాజీవం పంకజం యస్య తమివ స్థితం. వీరాసనే వసిష్ఠః ఏకం పాదమథైకస్మిన్ విన్యస్యోరౌ తు సంస్థితం ఇతరస్మింస్తథైవోరుం వీరాసనముదాహృతం ఇతి. తథా యోగసారే ఉత్తానితే కరతలే కరముత్తానితం పరం ఆదాయాంకగతం కృత్వా ధ్యాయేద్యస్తస్య సోంతరం ఇతి. భుజంగమోన్నద్ధజటాకలాపం కర్ణావసక్తద్విగుణాక్షసూత్రం కంఠప్రభాసంగ విశేషనీలాం
कृष्णत्वचं ग्रन्थिमतीं दधानम् भुजङ्गमेति भुजङ्गमेन उन्नद्धः उन्नमय्यबद्धः जटाकलापः येन तं तथोक्तम् कर्णावसक्तम् कर्णावलम्बि इत्यर्थः अत एव द्विगुणम् द्विरावृत्तम् अक्षसूत्रम् अक्षमाला यस्य तम् कण्ठप्रभाणाम् सङ्गेन मिश्रणेन विशेषनीलाम् अतिनीलाम् ग्रन्थिमतीम् बन्धनयुक्ताम् कृष्णत्वचम् कृष्णमृगाजिनम् दधानम् किञ्चित् प्रकाशस्तिमितोग्रतारैः भ्रूविक्रियायाम् विरतप्रसङ्गैः नेत्रैरविस्पन्दितपक्ष्ममालैः लक्ष्यीकृतघ्राणमधोमयूखैः किञ्चिदिति किञ्चित् प्रकाशाः ईषत्प्रकाशाः स्तिमिताः निश्चलाः उग्राश्च ताराः कनीनिकाः येषाम् तैः तारकाश्नः कनीनिका इत्यमरः भ्रूविक्रियायाम् भ्रूविक्षेपे विरतप्रसङ्गैः प्रसक्तिरहितैः अविस्पन्दितपश्ममालैः अचलितपश्मपङ्क्तिभिः अधः प्रसृताः मयूखाः येषाम् तैः अधोमयूखैः नेत्रैः त्रिनेत्रत्वात् बहुवचनम् लक्ष्यीकृतघ्राणम् नासाग्रनिविष्टदृष्टिम् इत्यर्थः करणान्यबहिष्कृत्य स्थाणुवन्निश्चलात्मकः आत्मानम् हृदये ध्यायेत् नासाग्रन्यस्तलोचनः इति योगसारे अवृष्टिसंरम्भमिवाम्बुवाहम् अपाम् इवाधारमनुत्तरङ्गम् अन्तश्चराणाम् मरुताम् निरोधात् निवातनिष्कम्पमिव प्रदीपम् अवृष्टीति अन्तश्चरन्तीति अन्तश्चराः तेषाम् मरुताम् प्राणादीनाम् निरोधाद्धेतोः अवृष्टिसंरम्भम् अविद्यमानवर्षसम्भ्रमम् अम्बुवाहम् इव स्थितम् एतेन प्राणनिरोधः सूचितः अनुत्तरङ्गम् अनुद्भूततरङ्गम् अपाम् आधारम् ह्रदमिव स्थितम् एतेन अपाननिरोधः सूचितः तथा निवाते निर्वातदेशे निष्कम्पम् निश्चलम् प्रदीपम् इव स्थितम् एतेन शेषवायुनिरोधः सूचितः निवातावाश्रयावातौ इत्यमरः कपालनेत्रान्तरलब्धमार्गैः ज्योतिः प्ररोहैरुदितैः शिरस्तः मृणालसूत्राधिकसौकुमार्याम् बालस्य लक्ष्मीम् ग्लपयन्तमिन्दोः कपालेति कपालनेत्रान्तरेण ब्रह्मकरोटिनेत्रविवरेण लब्धमार्गैः शिरस्तः ब्रह्मरन्ध्रात् पञ्चम्यास्तसिल्य उदितैः उद्भूतैः ज्योतिःप्ररोहैः तेजोङ्कुरैः मृणालसूत्राधिकम् सौकुमार्यम् मार्दवम् यस्यास्ताम् बालस्य इन्दोः शिरश्चन्द्रस्य लक्ष्मीम् ग्लपयन्तम् मनो नवद्वारनिषिद्धवृत्ती हृदि व्यवस्थाप्य समाधिवश्यम् यमक्षरम् क्षेत्रविदो विदुस्तम् आत्मानमात्मन्यवलोकयन्तम् मन इति नवभ्यः द्वारेभ्यः निषिद्धा निवर्तिता वृत्ति
वृत्तिः सञ्चारः यस्य तत्तथोक्तम् समाधिना प्रणिधानेन वश्यम् वशङ्गतम् यत्प्रत्ययः प्रणिधानम् समाधानम् समाधिश्च समाश्रयः इति हलायुधः मनः हृदि हृदयाख्ये अधिष्ठाने व्यवस्थाप्य तथा च वसिष्ठः यतो निर्याति विषयान् यस्मिंश्चैव प्रलीयते हृदयम् तद्विजानीयात् मनसः स्थितिकारणम् इति क्षेत्रविदः क्षेत्रज्ञाः पुरुषाः यम् न क्षरतीति अक्षरम् अविनाशिनम् विदुः विदन्ति विदो लटो वा इति झेर्जुस् तम् आत्मानम् आत्मनि स्वस्मिन् अवलोकयन्तम् साक्षात्कुर्वन्तम् स्वातिरेकेण परमात्मनः अभावादिति भावः स्मरस्तथा भूतमयुग्मनेत्रम् पश्यन्न दूरान् मनसाप्यधृश्यम् नालक्षयत्साध्वसन्नहस्तः स्रस्तम् शरम् चापमपि स्वहस्तात् स्मर इति स्मरः कामः तथा भूतम् पूर्वोक्तरूपम् मनसापि अधृश्यम् अयुग्मनेत्रम् विषमाक्षम् अदूरात् पश्यन् साध्वसेन सन्नहस्तः विश्लथपाणिः सन् स्वहस्तात् स्रस्तम् शरम् चापमपि चापञ्च नालक्षयत् न विवेद भीतो मुह्यतीति भावः निर्वाणभूयिष्ठमथास्य वीर्यम् सन्धुक्षयन्तीव वपुर्गुणेन अनुप्रयाता वनदेवताभ्याम् अदृश्यतस्थावरराजकन्या निर्वाणेति अथ निर्वाणेन नाशेन भूयिष्ठम् निर्वाणभूयिष्ठम् नष्टप्रायमित्यर्थः अस्य स्मरस्य वीर्यम् बलम् वपुर्गुणेन सौन्दर्येण सन्धुक्षयन्तीव पुनरुज्जीवयन्तीव स्थिता वनदेवताभ्याम् सखीभूताभ्याम् अनुप्रयाता अनुगता स्थावरराजकन्या पार्वती अदृश्यत दृष्टा अशोकनिर्भर्त्सितपद्मरागम् आकृष्टहेमद्युतिकर्णिकारम् मुक्ताकलापीकृतसिन्धुवारम् वसन्तपुष्पाभरणम् वहन्ती अशोकेति अशोकपुष्पेण निर्भर्त्सिताः तिरस्कृताः पद्मरागाः येन तत्तथोक्तम् आकृष्टहेमद्युतीनि आहृतस्वर्णाभरण वर्णानि कर्णिकाराणि यस्मिंस्तत्तथोक्तम् मुक्ताकलापीकृतानि सिन्धुवाराणि निर्गुण्डीकुसुमानि यस्मिंस्तत् सिन्धुवारेन्द्रसुरसौ निर्गुण्डीन्द्राणिकेत्यपि इत्यमरः वसन्तपुष्पाण्येव आभरणम् वहन्ति आवर्जिता किञ्चिदिवस्तनाभ्याम् वासो वसाना तरुणार्करागम् पर्याप्तपुष्पस्तबकावनम्रा सञ्चारिणी पल्लविनीलतेव आवर्जितेति स्तनाभ्याम् किञ्चिदावर्जितेव ईषदानमितेव तरुणार्कस्य राग इव रागो यस्य तत् बालार्कारुणमित्यर्थः उपमानपूर्वपदो बहुव्रीहिः उत्तरपदलोपश्च वासः वसाना आच्छादयन्ति अत एव
पर्याप्तपुष्पस्तबकावनम्रा पल्लविनी किसलयवती सञ्चारिणी लतेव स्थितेति शेषः। स्रस्ताम् नितम्बादवलम्बमाना पुनः पुनः केसरदामकाञ्चीम् न्यासीकृताम् स्थानविदा स्मरेण मौर्वीम् द्वितीयामिव कार्मुकस्य। स्रस्तामिति स्थानविदा निक्षेपयोग्यस्थानवेदिना स्मरेण न्यासीकृताम् निक्षेपीकृताम् कर्मणि प्रभवतीति कार्मुकम् धनुः। कर्मण उकञ् इत्युकञ् प्रत्ययः। तस्य द्वितीयाम् मौर्वीमिव स्थिताम्। अत्र हि न्यस्ता मौर्वी उत्तरत्र हरवैरनिर्यातनाय उपयुज्यते इति भावः। नितम्बात् स्रस्ताम् चलिताम् केसरदाम वकुलमाला सैव काञ्ची ताम् पुनः पुनः अवलम्बमाना हस्तेन धारयन्ती। सुगन्धिनिश्वासविवृद्धतृष्णम् बिम्बाधरासन्नचरम् द्विरेफम् प्रतिक्षणम् सम्भ्रमलोलदृष्टिः लीलारविन्देन निवारयन्ती। सुगन्धीति सुगन्धिभिः निश्वासैः विवृद्धतृष्णम् बिम्बतुल्यः अधरः बिम्बाधरः वृत्तौ मध्यपदलोपः स्यात् इति वामनः। तस्य आसन्नचरम् सन्निकृष्टचरम् द्विरेफम् भृङ्गम् प्रतिक्षणम् सम्भ्रमेण लोलदृष्टिः चञ्चलाक्षी सती लीलारविन्देन निवारयन्ती। ताम् वीक्ष्य सर्वावयवानवद्याम् रतेरपि ह्रीपदमादधानाम् जितेन्द्रिये शूलिनि पुष्पचापः स्वकार्यसिद्धिम् पुनराशशंसे। तामिति सर्वावयवेषु अनवद्याम् अगर्ह्याम् अवद्यपण्य इति निपातः। रतेः कामकलत्रस्यापि ह्रीपदम् लज्जानिमित्तम् आदधानाम् न्यूनताम् आवहन्तीमित्यर्थः। ताम् पार्वतीम् वीक्ष्य पुष्पचापः कामः जितेन्द्रिये दुर्जयेऽपीत्यर्थः। शूलिनि शिवे विषये स्वकार्यसिद्धिम् पुनः आशशंसे चकमे। पूर्वम् साध्वससन्नहस्तः इत्यादिना कार्यसिद्धेः उन्मूलितत्वाभिधानात् इह पुनः इत्युक्तम्। भविष्यतः पत्युः उमा च शम्भोः समाससादप्रतिहारभूमिम् योगात् स चान्तः परमात्मसंज्ञम् दृष्ट्वा परम् ज्योतिरुपारराम। भविष्यत इति उमा च भविष्यतः पत्युः शम्भोः प्रतिहारभूमिम् द्वारदेशम् समाससाद। स्त्रीद्वार्द्वारम् प्रतीहारः इत्यमरः। सः शम्भुश्च अन्तः परमात्मेति संज्ञा यस्य तत् परम् मुख्यम्। परम् दूरान्यमुख्येषु इति यादवः। ज्योतिः दृष्ट्वा साक्षात्कृत्य योगात् ध्यानात् योगः सन्नहनोपाय ध्यानसङ्गतियुक्तिषु इत्यमरः। उपारराम उपारतः। व्याङ्परिभ्योरमः इति परस्मैपदम्। ततो भुजङ्गाधिपतेः फणाग्रैः
अधः कथञ्चिद्धृतभूमिभागः शनैः कृतप्राणविमुक्तिरीशः पर्यङ्कबन्धम् निबिडम् बिभेद। तत इति ततः भुजङ्गाधिपतेः शेषस्य फणाग्रैः अधः भूमेरधः कथञ्चित् अतियत्नेन धृतः भूमिभागः स्वोपवेशनभूभागः यस्य सः तथोक्तः। वायुधारणाहित लाघवनिवृत्त्या भगवतः गुरुत्वादिति भावः। शनैः कृता प्राणानाम् प्राङ्निरुद्धानाम् विमुक्तिः पुनः सञ्चारः येन सह कृतप्राणविमुक्तिः ईशः निबिडम् दृढम् पर्यङ्कबन्धम् वीरासनम् बिभेद शिथिलीचकार। तस्मै शशंस प्रणिपत्य नन्दी शुश्रूषया शैलसुतामुपेताम् प्रवेशयामास च भर्तुरेणाम् भ्रूक्षेपमात्रानुमतप्रवेशाम्। तस्मा इति अथ नन्दी तस्मै भगवते क्रियाग्रहणाच्चतुर्थी प्रणिपत्य नमस्कृत्य शुश्रूषया सेवया निमित्तेन उपेताम् सेवार्थमागतामित्यर्थः। शैलसुताम् शशंस निवेदयामास। भर्तुः स्वामिनः भ्रूक्षेपमात्रेण भ्रूसंज्ञया एव अनुमतप्रवेशाम् अङ्गीकृतप्रवेशाम् एनाम् शैलसुताम् प्रवेशयामास च। तस्याः सखीभ्याम् प्रणिपातपूर्वम् स्वहस्तलूनः शिशिरात्ययस्य व्यकीर्यत त्र्यम्बकपादमूले पुष्पोच्चयः पल्लवभङ्गभिन्नः। तस्या इति तस्याः पार्वत्याः सखीभ्याम् पूर्वोक्ताभ्याम् स्वहस्तेन लूनः उपचितः पल्लवभङ्गभिन्नः किसलय शकलमिश्रः शिशिरात्ययस्य वसन्तस्य सम्बन्धी पुष्पोच्चयः पुष्पप्रकारः। हस्तादाने चेरस्तेये इति घञ्विषयकत्वात् कवीनाम् अयम् प्रामादिकः प्रयोगः इति वल्लभः। त्र्यम्बकपादमूले प्रणिपातपूर्वम् नमस्कारपूर्वकम् व्यकीर्यत विक्षिप्तः। उमापि नीलालकमध्यशोभी विस्रंसयन्ती नवकर्णिकारम् चकारकर्णच्युतपल्लवेन मूर्ध्ना प्रणामम् वृषभध्वजाय। उमेति उमापि नीलालकानाम् मध्ये शोभत इति तथोक्तम्। अलकन्यस्तमित्यर्थः। नवकर्णिकारम् विस्रंसयन्ती कर्णाच्युतः पल्लवः यस्य तेन मूर्ध्ना वृषभध्वजाय प्रणामम् चकार। क्रियाग्रहणात् सम्प्रदानत्वम्। अनन्यभाजम् पतिमाप्नुहीति सा तथ्यमेवाभिहिता भवेन। न हीश्वरव्याहृतयः कदाचित् पुष्णन्ति लोके विपरीतमर्थम्। अनन्येति सा कृतप्रणामा देवी भवेन हरेण अन्याम् न भजतीति तम् अनन्यभाजम्। भजो ण्विः इति ण्विप्रत्ययः।
सर्वनाम्नः वृत्तिमात्रे पूर्वपदस्य पुंवद्भावः पतिम् आप्नुहीति तथ्यम् सत्यमेव अभिहिता उक्ता उत्तरत्र तथैव सम्भवादिति भावः अभिदधातेः ब्रुवर्थस्य दुहादित्वात् अप्रधाने कर्मणि तः तथा हि ईश्वरव्याहृतयः महापुरुषोक्तयः कदाचिदपि लोके भुवने लोकस्तु भुवने जने इत्यमरः विपरीतम् विसंवादिनम् अर्थम् अभिधेयम् न पुष्णन्ति न बोधयन्तीत्यर्थः कामस्तु बाणावसरम् प्रतीक्ष्य पतङ्गवद्वह्निमुखम् विविक्षुः उमासमक्षम् हरबद्धलक्ष्यः शरासनज्याम् मुहुराममर्ष काम इति कामस्तु बाणावसरम् प्रतीक्ष्य उमासन्निधानात् अयमेव बाणप्रयोगसमयः इति ज्ञात्वा पतङ्गेन तुल्यम् पतङ्गवत् शलभवत् समौ पतङ्गशलभौ इत्यमरः तेन तुल्यम् क्रियाचेद्वतिः इति वतिप्रत्ययः वह्निमुखम् विविक्षुः प्रवेष्टुम् इच्छुः विशतेः सन्दन्तात् उप्रत्ययः उमायाः समक्षम् अक्ष्णः समीपम् उमासमक्षम् अव्ययीभावे शरत्प्रभृतिभ्यः इति समासान्तः अच् प्रत्ययः हरे बद्धलक्ष्यः सन् शरासनस्य ज्याम् मौर्वीम् मुहुः आममर्ष परामृष्टवान् अथोपनिन्ये गिरिशाय गौरी तपस्विने ताम्ररुचाकरेण विशोषिताम् भानुमतो मयूखैः मन्दाकिनी पुष्करबीजमालाम् अथेति अथ गौरी तपः अस्य अस्तीति तपस्वी अस्माया मेधास्रजो विनिः इति विनिप्रत्ययः तस्मै तपस्विने गिरिशाय ताम्ररुचा रक्तवर्णेन करेण भानुमतः अंशुमतः मयूखैः विशोषिताम् मन्दाकिन्याः पुष्कराणि पद्मानि तेषाम् बीजानि तेषाम् मालाम् जपमालिकाम् उपनिन्ये समर्पितवती प्रतिग्रहीतुम् प्रणयिप्रियत्वात् त्रिलोचनस्तामुपचक्रमे च सम्मोहनम् नाम च पुष्पधन्वा धनुष्यमोघम् समधत्तबाणम् प्रतिग्रहीतुमिति त्रिलोचनश्च प्रणयिप्रियत्वात् अर्थिप्रियत्वात् ताम् अक्षमालाम् प्रतिग्रहीतुम् स्वीकर्तुम् उपचक्रमे पुष्पम् धनुः यस्य सः पुष्पधन्वा कामश्च वा संज्ञायाम् इत्यनङ्गादेशः सम्मोह्यते अनेनेति सम्मोहनम् नाम नामेति प्रसिद्धौ अमोघम् बाणम् सायकम् धनुषि समधत्त संहितवान् हरस्तु किञ्चित् परिलुप्तधैर्यः चन्द्रोदयारम्भ इवाम्बुराशिः उमामुखे बिम्बफलाधरोष्ठे व्यापारयामास विलोचनानि हर इति हरस्तु हरः अपि चन्द्रोदयारम्भे
अम्बुराशिरिव किञ्चित् ईषत् परिलुप्तधैर्यः न तु प्राकृतजनवत् अत्यन्तलुप्तधैर्य इति भावः। बिम्बफलतुल्यः अधरोष्ठः यस्य तस्मिन् उमामुखे विलोचनानि व्यापारयामास। त्रिभिरपि लोचनैः साभिलाषम् अद्राक्षीत् इत्यर्थः। एतेन भगवतः रतिभावोदयः उक्तः। विवृण्वती शैलसुतापि भावम् अङ्गैः स्फुरद्बालकदम्बकल्पैः साचीकृता चारुतरेण तस्थौ मुखेन पर्यस्तविलोचनेन। विवृण्वतीति शैलसुतापि स्फुरद्बालकदम्बकल्पैः विकसत्कोमलनीपसदृशैः पुलकितैरित्यर्थः। ईशदसमाप्तौ इत्यादिना कल्पप्रत्ययः। अङ्गैः भावम् रत्याख्यम् विवृण्वती प्रकाशयन्ती चारुतरेण पर्यस्तविलोचनेन व्रीडाविभ्रान्तनेत्रेण मुखेन असाचि साचि सम्पद्यमाना साचीकृता तिर्यक्कृता। तिर्यगर्थे साचितिरः इत्यमरः। तस्थौ ह्रिया मुखम् साचीकृत्य स्थिता इत्यर्थः। न केवलम् हरस्यैव देव्या अपि उदितः रतिभाव इति भावः। अथेन्द्रियक्षोभमयुग्मनेत्रः पुनर्वशित्वात् बलवन्निगृह्य हेतुम् स्वचेतो विकृतेर्दिदृक्षुः दिशामुपान्तेषु ससर्ज दृष्टिम्। अथेति अथ अयुग्मानि नेत्राणि यस्य सः अयुग्मनेत्रः त्रिनेत्रः वशित्वात् जितेन्द्रियत्वात् इन्द्रियक्षोभम् पूर्वोक्तम् इन्द्रियविकारम् पुनः बलवत् दृढम् निगृह्य निवार्य स्वचेतो विकृतेः स्वचित्तविकारस्य हेतुम् कारणम् दिदृक्षुः द्रष्टुमिच्छुः दिशाम् उपान्तेषु दृष्टिम् ससर्ज प्रसारयामास। स दक्षिणापाङ्गनिविष्टमुष्टिम् नतांसम् आकुञ्चितसव्यपादम् ददर्श चक्रीकृतचारुचापम् प्रहर्तुमभ्युद्यतम् आत्मयोनिम्। स इति सः भगवान् दक्षिणापाङ्गे निविष्टा स्थिता मुष्टिः यस्य तम् नतांसम् आकुञ्चितः सव्यपादः यस्य तम् आलीढाख्यस्थानके स्थितमित्यर्थः। चक्रीकृतचारुचापम् मण्डलीकृतसौम्यकोदण्डम् प्रहर्तुम् अभ्युद्यतम् आत्मयोनिम् मनोभवम् ददर्श। आलीढलक्षणमाह यादवः। स्थानानि धन्विनाम् पञ्च तत्र वैशाखमस्त्रियाम् वितस्त्यन्तरगौ पादौ मण्डलम् तोरणाकृति। समानौ स्यात् समपदम् आलीढम् पदमग्रतः दक्षिणम् वाममाकुञ्च्य प्रत्यालीढम् विपर्यये इति। तपः परामर्श विवृद्धमन्योः भ्रूभङ्गदुष्प्रेक्ष्य मुखस्य तस्य स्फुरन्नुदर्चिः सहसा तृतीयात् अक्ष्णः कृशानुः किल निष्पपात। तप इति तपः परामर्शेन तपसः आस्कन्दनेन विवृद्धमन्योः प्रवृद्धकोपस्य
భ్రూభంగేన దుష్ప్రేక్ష్యం దుర్దర్శం ముఖం యస్య తస్య హరస్య తృతీయాత్ అక్ష్ణః స్ఫురన్ ఉద్దీప్యమానః ఉదర్చిః ఉద్భూతజ్వాలః కృశానుః అగ్నిః సహసా అతర్కితమేవ అతర్కితే తు సహసా ఇత్యమరః నిష్పపాత కిల నిశ్చక్రామ ఖలు. క్రోధం ప్రభో సంహర సంహరేతి యావద్గిరః ఖే మరుతాం చరంతి తావత్స వహ్నిర్భవనేత్ర జన్మా భస్మావశేషం మదనం చకార. క్రోధమితి హే ప్రభో స్వామిన్ క్రోధం సంహర సంహర నివర్తయ నివర్తయ. చాపలే ద్వే భవత ఇతి వక్తవ్యం ఇతి వార్తికేన ద్విత్వం. సంభ్రమేణ వృత్తిః చాపలం ఇతి కాశికా. ఇత్యేవం మరుతాం దేవానాం గిరః వాచః ఖే వ్యోమ్ని యావచ్చరంతి ప్రవర్తంతే తావత్ తత్కాలమేవ భవస్య నేత్రా జన్మ యస్య సహ భవనేత్రజన్మా. అవర్జ్యో బహువ్రీహిర్వ్యధికరణో జన్మాద్యుత్తరపదః ఇతి వామనః. స వహ్నిః మదనం భస్మైవ అవశేషః యస్య తం భస్మావశేషం చకార దదాహేత్యర్థః. తీవ్రాభిషంగ ప్రభవేణ వృత్తిం మోహేన సంస్తంభయతేంద్రియాణాం అజ్ఞాతభర్తృవ్యసనా ముహూర్తం కృతోపకారే రతిర్బభూవ. తీవ్రేతి తీవ్రాభిషంగ ప్రభవేణ అతిదుస్సహాభిభవ సంభవేన అభిషంగస్త్వభిభవే సంగ ఆక్రోశనేపి చ ఇతి వైజయంతి. ఇంద్రియాణాం చక్షురాదీనాం వృత్తిం వ్యాపారం సంస్తంభయత ప్రతిబధ్నత మోహేన మూర్ఛయా కర్త్రా రతిః మదనభార్యా ముహూర్తం అజ్ఞాతం భర్తృవ్యసనం భర్తృనాశః యయాసా తథోక్తా సతీ కృతోపకారేవ బభూవ. సహసా దుఃఖోపనిపాతాత్ ముమూర్ఛేత్యర్థః. మోహేన దుఃఖ సంవేదనాభావాత్ తస్య ఉపకారకత్వోక్తిః. తమాశు విఘ్నం తపసస్తపస్వీ వనస్పతిం వజ్ర ఇవావభజ్య స్త్రీసన్నికర్షం పరిహర్తుమిచ్చన్ అంతర్దధే భూతపతిః స భూతః. తమితి తపస్వీ తపోనిష్ఠః భూతపతిః శివః తపసః విఘ్నం అంతరాయభూతం తం కామం ఆశు వజ్రః అశనిః వనస్పతిం వృక్షం ఇవ అవభజ్య భంక్త్వా స్త్రీసన్నికర్షం స్త్రీసన్నిధానం పరిహర్తుం ఇచ్చన్ తస్య అనర్థహేతుత్వాదితి భావః. సభూతః సగణః సన్ అంతర్దధే. శైలాత్మజాపి పితుః ఉచ్ఛిరసోభిలాషం వ్యర్థం సమర్థ్య లలితం వపురాత్మనశ్చ సఖ్యో సమక్షమితి చ అధికజాతలజ్జా శూన్యా జగామ భవనాభిముఖీ కథంచిత్. శైలాత్మజేతి శైలాత్మజా పార్వతీ అపి ఉచ్ఛిరసః ఉన్నతశిరసః మహతః పితుః అభిలాషం
హరః వరోస్త్వితి మనోరథం లలితం సుందరం ఆత్మనః వపుశ్చ వ్యర్థం నిష్ఫలం సమర్థ్య విచార్య సఖ్యోః సమక్షం పుర ఇతి చ హేతునా అధికం జాతలజ్జా సమానజన సమక్షం అవమానస్య అతిదుస్సహత్వాదితి భావః. శూన్యా నిరుత్సాహా సతి కథంచిత్ కృచ్ఛ్రేణ భవనస్య అభిముఖీ జగామ. సపది ముకులితాక్షీం రుద్రసంరంభభీత్యా దుహితరమనుకంప్యాం అద్రిరాదాయ దోర్భ్యాం సురగజ ఇవ బిభ్రత్ పద్మినీం దంతలగ్నాం ప్రతిపథగతిరాసీత్ వేగదీర్ఘీకృతాంగః. సపదీతి సపది అద్రిః హిమవాన్ రుద్రస్య సంరంభాత్ కోపాత్ భీత్యా సంరంభః సంభ్రమే కోపే ఇతి విశ్వః. ముకులితాక్షీం నిమీలితనేత్రాం బహువ్రీహౌ సత్యక్ష్ణోః స్వాంగాత్ శచ్ ఇతి శచ్ ప్రత్యయః. షిద్గౌరాదిభ్యశ్చ ఇతి ङीष्. అనుకంపితుం అర్హాం అనుకంప్యాం రుహలోర్ణ్యత్ ఇతి ణ్యత్ ప్రత్యయః. దుహితరం దోర్భ్యాం ఆదాయ దంతయోర్లగ్నాం పద్మినీం నలినీం బిభ్రత్ సురగజ ఇవ వేగేన రయేణ దీర్ఘీకృతాంగః ఆయతీకృత శరీరః సన్ పంథానం ప్రతి గతా మార్గానుసారిణీ గతిః యస్య సః ప్రతిపథగతిః ఆసీత్ పంథానం అనుసృత్య జగామేత్యర్థః. ఇతి శ్రీమన్మహామహోపాధ్యాయ కోలాచల మల్లినాథ సూరి విరచితయా సంజీవినీ సమాఖ్యయా వ్యాఖ్యయా సమేతః శ్రీ కాళిదాసకృతౌ కుమారసంభవే మహాకావ్యే మదనదహనో నామ తృతీయः సర్గः.